ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇವತ್ತು ಸಿದ್ಧಿಯೋಗದ ಏಕಾದಶಿ. ಈ ಏಕಾದಶಿಯ ಹೆಸರು ಪದ್ಮಿನಿ ಏಕಾದಶಿ. ಈ ಏಕಾದಶಿಯು ಅಧಿಕ ಮಾಸದಲ್ಲಿ ಬಂದಿರುವುದರಿಂದ ಈ ಏಕಾದಶಿಯು ತುಂಬಾ ಹೆಚ್ಚು ಫಲವನ್ನು ಕೊಡುತ್ತದೆ. ಇದು ಶ್ರೀ ವಿಠ್ಠಲ ದೇವರ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ, ಸಂಜೆ ಹಾಗೂ ನಾಳೆ ಬೆಳಿಗ್ಗೆ 108 ಬಾರಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸಾವಿರಾರು ಯಜ್ಞಗಳನ್ನು ಮಾಡಿದ ಪುಣ್ಯಫಲ ಲಭಿಸುತ್ತದೆ. ತಾಪತ್ರಯಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ, ಶಾಂತ ಮನಸ್ಸು ದೊರೆಯುತ್ತದೆ, ಪಾಪಗಳು ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಈ ಜೀವನದ ನಂತರ ವೈಕುಂಠದಲ್ಲಿ ವಾಸ ಮಾಡುವ ಸೌಭಾಗ್ಯ ದೊರೆಯುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಕೆಲವರಿಗೆ ಅಧಿಕ ಬಿಕ್ಕಳಿಕೆಯು ಬರುತ್ತಿರುತ್ತದೆ. ಅಂಥವರು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. 5 ಏಲಕ್ಕಿ ಸಿಪ್ಪೆಯನ್ನು ತೆಗೆದುಕೊಳ್ಳಿ. ನಂತರ ಈ ಸಿಪ್ಪೆಗಳನ್ನು ಒಂದು ಲೋಟ ನೀರಿಗೆ ಹಾಕಿ 5 ನಿಮಿಷ ಕುದಿಸಿ. ನಂತರ ಈ ಕಷಾಯವನ್ನು ಸೇವಿಸಿ. ಈ ರೀತಿ ಮಾಡುವುದರಿಂದ ಬಿಕ್ಕಳಿಕೆಯು ಹತೋಟಿಗೆ ಬರುತ್ತದೆ. ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸುವ ಮೊದಲು ವೈದ್ಯರನ್ನು ಸಂಪರ್ಕಿಸಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ವಿಠ್ಠಲಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಯಜ್ಞ ವಿಧಾಯಕ ಚೇತಾಃ ಸಕಲ ಪ್ರತಿಪಕ್ಷ ಸಿಂಧುವಡವಾಗ್ನಿಃ ಶ್ರೀಮದ್ಗಿರಿಧರ ಪದಯುಗ ಸೇವನ ಪರಿನಿಷ್ಠ ಹೃತ್ಸರೋಜಶ್ಚ. ಯಜ್ಞ ವಿಧಾಯಕ ಚೇತಾಃ ಸಕಲ ಪ್ರತಿಪಕ್ಷ ಸಿಂಧುವಡವಾಗ್ನಿಃ ಶ್ರೀಮದ್ಗಿರಿಧರ ಪದಯುಗ ಸೇವನ ಪರಿನಿಷ್ಠ ಹೃತ್ಸರೋಜಶ್ಚ. ಯಜ್ಞ ವಿಧಾಯಕ ಚೇತಾಃ ಸಕಲ ಪ್ರತಿಪಕ್ಷ ಸಿಂಧುವಡವಾಗ್ನಿಃ ಶ್ರೀಮದ್ಗಿರಿಧರ ಪದಯುಗ ಸೇವನ ಪರಿನಿಷ್ಠ ಹೃತ್ಸರೋಜಶ್ಚ. ಯಜ್ಞ ವಿಧಾಯಕ ಚೇತಾಃ ಸಕಲ ಪ್ರತಿಪಕ್ಷ ಸಿಂಧುವಡವಾಗ್ನಿಃ ಶ್ರೀಮದ್ಗಿರಿಧರ ಪದಯುಗ ಸೇವನ ಪರಿನಿಷ್ಠ ಹೃತ್ಸರೋಜಶ್ಚ. ಯಜ್ಞ ವಿಧಾಯಕ ಚೇತಾಃ ಸಕಲ ಪ್ರತಿಪಕ್ಷ ಸಿಂಧುವಡವಾಗ್ನಿಃ ಶ್ರೀಮದ್ಗಿರಿಧರ ಪದಯುಗ ಸೇವನ ಪರಿನಿಷ್ಠ ಹೃತ್ಸರೋಜಶ್ಚ. ಯಜ್ಞ ವಿಧಾಯಕ ಚೇತಾಃ ಸಕಲ ಪ್ರತಿಪಕ್ಷ ಸಿಂಧುವಡವಾಗ್ನಿಃ ಶ್ರೀಮದ್ಗಿರಿಧರ ಪದಯುಗ ಸೇವನ ಪರಿನಿಷ್ಠ ಹೃತ್ಸರೋಜಶ್ಚ. ಯಜ್ಞ ವಿಧಾಯಕ ಚೇತಾಃ ಸಕಲ ಪ್ರತಿಪಕ್ಷ ಸಿಂಧುವಡವಾಗ್ನಿಃ ಶ್ರೀಮದ್ಗಿರಿಧರ ಪದಯುಗ ಸೇವನ ಪರಿನಿಷ್ಠ ಹೃತ್ಸರೋಜಶ್ಚ. ಯಜ್ಞ ವಿಧಾಯಕ ಚೇತಾಃ ಸಕಲ ಪ್ರತಿಪಕ್ಷ ಸಿಂಧುವಡವಾಗ್ನಿಃ ಶ್ರೀಮದ್ಗಿರಿಧರ ಪದಯುಗ ಸೇವನ ಪರಿನಿಷ್ಠ ಹೃತ್ಸರೋಜಶ್ಚ. ಯಜ್ಞ ವಿಧಾಯಕ ಚೇತಾಃ ಸಕಲ ಪ್ರತಿಪಕ್ಷ ಸಿಂಧುವಡವಾಗ್ನಿಃ ಶ್ರೀಮದ್ಗಿರಿಧರ ಪದಯುಗ ಸೇವನ ಪರಿನಿಷ್ಠ ಹೃತ್ಸರೋಜಶ್ಚ. ಯಜ್ಞ ವಿಧಾಯಕ ಚೇತಾಃ ಸಕಲ ಪ್ರತಿಪಕ್ಷ ಸಿಂಧುವಡವಾಗ್ನಿಃ. श्रीमद्गिरिधरपदयुग सेवन परिनिष्ट हृत्सरोजश्च यज्ञविधायकचेताः सकलप्रतिपक्ष सिन्धुवडवाग्निः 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 श्रीमद्गिरिधरपदयुग सेवन परिनिष्ट हृत्सरोजश्च यज्ञविधायकचेताः सकलप्रतिपक्ष सिन्धुवडवाग्निः। श्रीमद्गिरिधरपदयुगसेवनपरिनिष्टहृत्सरोजश्च। यज्ञविधायकचेताः सकलप्रतिपक्षसिन्धुवडवाग्निः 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 श्रीमद्गिरिधरपदयुगसेवनपरिनिष्टहृत्सरोजश्च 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 यज्ञविधायकचेताः सकलप्रतिपक्षसिन्धुवडवाग्निः। श्रीमद्गिरिधरपदयुगसेवनपरिनिष्टहृत्सरोजश्च। यज्ञविधायकचेताः सकलप्रतिपक्षसिन्धुवडवाग्निः श्रीमद्गिरिधरपदयुगसेवनपरिनिष्टहृत्सरोजश्च। यज्ञविधायकचेताः सकलप्रतिपक्षसिन्धुवडवाग्निः श्रीमद्गिरिधरपदयुगसेवनपरिनिष्टहृत्सरोजश्च। यज्ञविधायकचेताः सकलप्रतिपक्षसिन्धुवडवाग्निः श्रीमद्गिरिधरपदयुगसेवनपरिनिष्टहृत्सरोजश्च।